श्री शिवमंगल स्तोत्रम। मंगलम भगवान शंभुर्मंगलम पुरुषासनः मंगलम सोम सूर्याग्नि लोचनो मम मंगलम। यन्मंगलम कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मंगलम। मंगलम पार्वतीनाथो मंगलम जाह्नवीधरः मंगलम गिरिजा देवी मंगलम सर्वमंगला। गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मंगलम। त्रिपुरं हन्तु कामस्य दिक्षोर अंधकासुरं भवान्या यत् कृतं भर्तुस्तन्मे भवतु मंगलम। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलं कार्यं तन्मे भवतु मंगलम। हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मंगलम। यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संसारणात् पुंसां सर्वतो जयमंगलम्। मंगलम भगवान शंभुर्मंगलम पुरुषासनः मंगलम सोम सूर्याग्नि लोचनो मम मंगलम। यन्मंगलम कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मंगलम। मंगलम पार्वतीनाथो मंगलम जाह्नवीधरः मंगलम गिरिजा देवी मंगलम सर्वमंगला। गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मंगलम। त्रिपुरं हन्तु कामस्य दिक्षोर अंधकासुरं भवान्या यत् कृतं भर्तुस्तन्मे भवतु मंगलम। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलं कार्यं तन्मे भवतु मंगलम। हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मंगलम। यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संसारणात् पुंसां सर्वतो जयमंगलम्। मंगलम भगवान शंभुर्मंगलम पुरुषासनः मंगलम सोम सूर्याग्नि लोचनो मम मंगलम। यन्मंगलम कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मंगलम। मंगलम पार्वतीनाथो मंगलम जाह्नवीधरः मंगलम गिरिजा देवी मंगलम सर्वमंगला। गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मंगलम। त्रिपुरं हन्तु कामस्य दिक्षोर अंधकासुरं भवान्या यत् कृतं भर्तुस्तन्मे
तन्मे भवतु मङ्गलम्। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला। गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला। गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य
गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर
लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी
मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्यायत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्यायत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्यायत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला
तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला। गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला। गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला। गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम्
भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मे नायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिग्चोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य
गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिक्षोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिक्षोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषण केयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत् पुरा तारकं जेतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गला गिरीन्द्रस्य च मेनायस्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिक्षोर अन्धकासुरम् भवान्या यत् कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वर आज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्
हारभूषण केयूर लीला भुजगभूषयोः सेवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसारणात् पुंसां सर्वतो जयमङ्गलम्।